मंत्र खत्म होने से पहले आपका दुश्मन टुकड़े में बंट जाएगा, क्योंकि शत्रु प्रजाति के लोगों के अंदर किसी भोले भाले इंसान को टुकड़े करने का कुविचार बहुत ज्यादा मात्रा में भरा होता है भक्तों। चाहे परिवार में फूट डालकर टुकड़े में बांटने का कार्य हो या किसी के जिंदगी को टुकड़े में बांटकर बर्बाद करने का कार्य हो, इन दुष्ट शत्रुओं के अंदर ऐसे कई प्रकार के कुविचार कूट कूट कर भरा होता है भक्तों। लेकिन शायद इन्हें ये नहीं पता होता है कि इस संसार में सभी प्रकार के समस्याओं का समाधान मौजूद है। अगर आप भी किसी दुष्ट विचार रखने वाले पापी शत्रुओं से परेशान हैं, जो आपके जीवन से खुशियों को छीनकर दुखों की वारिस करना चाहता है, तो आप चिंता से मुक्त होकर सही कर्म करते हुए इन मंत्रों का उच्चारण पाठ श्रवण करके देख लें भक्तों। जो शत्रु आपका जीना मुश्किल कर दिया है, सूर्य देव के इन मंत्रों के प्रभाव से वैसे दुष्ट पापी शत्रुओं के जीवन में ग्रहण लगना प्रारंभ हो जाएगा भक्तों। मान्यता है जो भी भक्त सच्ची श्रद्धा भाव से 21, 51 या 108 दिन तक इन मंत्रों का जाप करते हैं या मंत्र उच्चारण पाठ को पूरा 108 बार श्रवण करते हैं, उन्हें शत्रु बाधा से शीघ्र मुक्ति मिलने के साथ ही सभी सुखों की प्राप्ति होती है भक्तों। मंत्र उच्चारण पाठ को सुनते समय भगवान सूर्य का ध्यान करते हुए नियम अनुसार मंत्र संख्या पर अपना ध्यान केंद्रित करते हुए मंत्र उच्चारण पाठ को पूरा 108 बार जरूर सुने। सूर्य देव आपके शत्रुओं को आपसे दूर करके जीवन में खुशियों का संचार करना प्रारंभ कर देंगे, क्योंकि यह बहुत ही प्रभावशाली और लाभकारी मंत्र है भक्तों। सच्ची श्रद्धा भाव से पूरा सुने। प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात्। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात्। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात्। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात्। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात्। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात्। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः
प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः
प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः
प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ते गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ते गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ते गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ते गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ते गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ते गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ते गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ते गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ते गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः
प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः
प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः
प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति
गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय
सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः
प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः
प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः
प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ते गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः प्रातर्भजामि सवितारमन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्ते गोकण्ठबन्धनविमोचनमादिदेवम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को सुखमय बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करते हुए सूर्य भगवान पर भरोसा रखें। सूर्य देव आपकी सभी मनोकामनाओं की पूर्ति अतिशीघ्र करेंगे भक्तों।